ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इति ग्रन्थस्य वयं संज्ञाप्रकरणं पठन्तः स्मः। तस्मिन् संज्ञाप्रकरणे गतपाठे तावत् अस्माभिः विचारः कृतः यत् तत्र आदिरन्तेन सहेता इत्यनेन सूत्रेण तत्र प्रत्याहाराः सिद्धाः भवन्ति, अण् अच् अक् अल् इत्यादयः। समीचीनं। ततः परम् अस्माभिः उपदेशे जनुनासिक इत् इति सूत्रं पठितं। तत्र सद्यः प्रयोजनं यद् उक्तं तद् रप्रत्याहारस्य निर्माणं। र इत्याख्यः प्रत्याहारः अस्माभिः निर्मातव्यः वर्तते। तदर्थं लण् इत्यस्मिन् सूत्रे लकारोत्तरवर्तीयः अकारः अस्ति, तस्य अकारस्य इत् संज्ञा अपेक्षिता अस्ति। तस्य इत् संज्ञायाः परमेव तत्र र प्रत्याहारस्य सिद्धिः भविष्यति। स च लण् इत्यस्मिन् सूत्रे विद्यमानः यः लकारोत्तरवर्ती अकारः सः न अन्त्यः वर्णः न च हल् वर्णः इति कृत्वा हलन्त्यम् इत्यनेन सूत्रेण तस्य इत् संज्ञा न भवति। अतः अत्र सूत्रारम्भः कृतः आसीत् उपदेशे जनुनासिक इत्, तस्य च अर्थः अस्माभिः दृष्टः। तत्र अजनुनासिक इत् इत्येव उक्तं। कुत्वयुक्तः प्रयोगः अगनुनासिक इत् इति तु नोक्तं। तत्र च विभिन्नानि प्रयोजनानि अस्माभिः विचारितानि, आलोडितानि। ततः परं कः वर्णः तत्र अनुनासिकः भवति, कश्च वर्णः अनुनासिकः न भवति इत्यस्मिन् विषये प्रतिज्ञानुनासिक्याः पाणिनीयाः इति काचित् वैयाकरणपरिपाटी दीक्षितेन अस्माकं कृते अत्र उक्ता। तस्य च वचनस्य अस्माभिः तत्र व्याख्यानं ज्ञातं। व्याख्यात्रा तस्य वचनस्य अस्माकं कृते बोधः कारितः। तस्य च वचनस्य प्रयोजनम् अपि अस्माभिः दृष्टं। किञ्च तत्र शिष्यपरम्परया अनुनासिकत्वानुनासिकत्वम् अस्माभिः भवति बोध्यम् इति तत्र काचित् परिपाटी अपि अस्मदीया ज्ञाता। कालक्रमेण अयं विषयः इतोपि भवतां स्फुटः भविष्यति। तत्र अवशिष्टाः यदि सद्यः संशयाः स्युः तेषाम् अग्रे निवारणं निश्चयेन भविष्यति। भवतु। ततः परं तत्र लण् सूत्रे यः विद्यमानः अकारः अस्ति ततः आरभ्य तेन अकारेण सह हयवरट् इति सूत्रस्य यः रेफः वर्तते ततः तद्रेफादारभ्य एतेन अकारेण सह एकः प्रत्याहारः सिद्धः भवति। सः प्रत्याहारः र इति प्रत्याहारः भवति। तदर्थं मूले पङ्क्तिः आरब्धा आसीत् लणसूत्रस्थ अवर्णेन सह उच्चार्यमाणः रेफः रलयोः संज्ञा इति। एवं खलु। अस्याः पङ्क्तेः एव वयं व्याख्याने आस्म गतपाठे। तत्र व्याख्याने उक्तं लणसूत्रस्थेति। ततः अग्रे लणसूत्रे तिष्ठतीति लणसूत्रस्थः सः च असौ वर्णश्च लणसूत्रस्थावर्णः। एतावत् पर्यन्तं गते पाठे अस्माभिः
विचारितमासीत्, विग्रहः दृष्टः आसीत् मूले लणसूत्रस्थावरणेन इत्यस्य उक्तस्य पदस्य। समीचीनम्। अग्रे कथयति तेन सह उच्चार्यमाणः रेफः इति। तत्र वाक्ये लणसूत्रस्थावरणेन ततः अनन्तरं अव्ययमस्ति किं सः, सः इति अव्ययं वर्तते। ततः उच्चार्यमाणः रेफः इति। उच्चार्यमाणः इति पदं रेफः इत्यस्य विशेषणं भवति इति। नाम लणसूत्रस्थावरणेन, नाम सूत्रे विद्यते यः अवर्णः, तेन अवर्णेन सः उच्चार्यमाणः यः रेफः वर्तते, अथवा एतदेव भवन्तः एवमपि वक्तुं शक्नुमः, तत्र यः हयवर्ट् इति सूत्रे रेफः वर्तते सः लणसूत्रस्थेन अवर्णेन सह उच्चार्यते यदि, तर्हि तत्र र इति प्रत्याहारः सिद्धः भवति इति। वैपरीत्येन वा कथयन्तु अथवा तत्र व्युत्क्रमेण वा कथयन्तु, क्रमेण वा कथयन्तु, विषयस्तु समानः। तत्र ग्रन्थकारेण मूले उक्तमस्ति लणसूत्रस्थ अवर्णेन सह, नाम तत्तेन इत्संज्ञकः वर्णः आदौ स्वीकृतः, तेन सह यः उच्चार्यते कः, हयवरट् इत्यस्य रेफः। एतमेव विषयं भवन्तः एवमपि वक्तुं शक्नुवन्ति अन्वयक्रमेण। कथं? हयवरट् इति सूत्रे विद्यमानः रेफः लणसूत्रस्थेन अवर्णेन सह यदा उच्चार्यते तदा तत्र र इति प्रत्याहारः सिद्धः भवति। अतः एव तत्र उक्तं किम्? उच्चार्यमाणः रेफः रलयोः संज्ञा अर्थात् रलयोः बोधकः भवति इत्यर्थः। एवं खलु? तर्हि तत्र किमुच्यते? तेन सह उच्चार्यमाणः रेफः अग्रे व्याख्यायां र इत्येवं रूपः, र तत्र एवं तस्य रूपं भवति, रेफलकारयोः संज्ञा इत्यर्थः। नाम रेफलकारयोः सह संज्ञा बोधकः भवति, सः प्रत्याहारः। समीचीनं। तर्हि अस्माभिः ज्ञातं यत् हयवरट् इति सूत्रस्य र इति वर्णादारभ्य लण इति सूत्रस्य लकारोत्तरवर्ती यः अस्ति अ इति वर्णः इत्संज्ञकः, यस्य च इत्संज्ञा अस्माभिः उपदेशे जनुनासिक इत् इत्यनेन सूत्रेण विहिता, तेन इत्संज्ञकेन तत्र अयम् एकः प्रत्याहारः सिद्धः भवति आदिरन्त्येन सहेता इति। आदिः तत्र आदिरन्त्येन सहेता, अन्त्येन इता सहितः, अन्त्येन इत्कः, अन्त्यः इत्कः अवर्णः अत्र अस्माभिः अन्त्यः स्वीकृतः वर्तते, अन्त्येन इता सहितः आदिः यः वर्णः वर्तते तत्र हयवरट् इत्यस्य रेफः, सः आदिवर्णः अत्र अस्माभिः विवक्षितः वर्तते। अतः तस्यैव आद्यत्वं स्वीकृतं। तत्र अस्माभिः किमर्थं तस्य अपि आदित्वं भवति, केवलस्य सूत्रस्य आद्यस्य एव वर्णस्य आदित्वं न भवति इति विषयः अस्माभिः पूर्वं विस्तरेण चर्चितः वर्तते। अतः तं विषयं भवन्तः जानन्ति। समीचीनम्। आदिः नाम एषः रेफः आदिः तत्र मध्यगानां मध्यगाः तत्र बहवः न सन्ति, एकः एव वर्तते ल इति वर्णः। स्वस्य च संज्ञा स्यात्, नाम सः रेफः स्वस्य अपि बोधकः भवति, मध्यस्थस्य अथवा मध्यगस्य ल इति वर्णस्यापि बोधकः भवति। अतः र इत्यस्मिन् प्रत्याहारे आहत्य कति वर्णाः भवन्ति इति चेत् अत्र वर्णद्वयम् एव भवति। एकः वर्णः ऋ इति, अपरः च वर्णः ल इति, तावदेव। समीचीनम्। हयवरट् इत्यत्र यः रट् नाम रेफानन्तरं
तत्र यः ट अस्ति तस्य तु ग्रहणं न भवति। तस्य ग्रहणं किमर्थं न भवति इत्यस्मिन् विषये वयम् अचिरेण एव तत्र प्रमाणपूर्वकम् अग्रे विषयं पठिष्यामः यत् हयवरट् इत्यस्य सूत्रस्य टकारस्य ग्रहणं कुतः न। एवमेव इतसंज्ञकाः ये भवन्ति वर्णाः तेषां प्रत्याहारे ग्रहणं कुतः न भवति इत्येतं विषयमपि युक्त्या वयम् अग्रे प्रतिपादयिष्यामः। भवतु। अतः र इति प्रत्याहारः सिद्धः। अग्रे किं कथयन्नस्ति व्याख्याता तत् पश्यामः। कथयति वस्तुतस्तु रप्रत्याहारः एव नास्ति इति शब्देन्दुशेखरे व्यक्तम्। नाम शब्देन्दुशेखरे तत्र एवं रीत्या प्रतिपादितं वर्तते। केन? नागोजिभट्टेन, अर्थात् नागेशः नव्यपरम्पराधुरीधौरेयः प्रसिद्धः कश्चन वैयाकरणः, यस्य नव्यप्रपञ्चे परमं प्रामाण्यं स्वीक्रियते। समीचीनं। परन्तु सर्वेन दीक्षितानुयायिनः तु नागेशस्य बहून् सिद्धान्तान् नाङ्गीकुर्वन्ति, परन्तु नागेशस्य वचनेषु युक्तिः भवति। सः महान् पण्डितः, यथा अलङ्कारजगति पण्डित जगन्नाथः महापण्डितः, तद्वद् व्याकरणे नव्यव्याकरणे नागेशः महापण्डितः। अस्तु, तस्य विषये कदाचित् सति प्रसङ्गे सति पुनः कथयिष्यामः। अग्रे अग्रे यथा यथा यदा यत्र यत्र प्रसङ्गाः आगमिष्यन्ति। सद्यः तु वयं ग्रन्थकारानुसारं गच्छामः। अत्रापि प्रसङ्गः आरब्धः वर्तते। किञ्चित् अस्माकं कृते तत्र इङ्गितं कृतवान् अस्ति व्याख्या, इङ्गितं दत्तवान् अस्ति व्याख्याता। किं नाम एवं रीत्या तत्र अस्य खण्डनमस्ति। भोः, नाम रप्रत्याहारः यः अस्ति तस्य नागेशेन खण्डनं कृतम् अस्ति। अतः एव उक्तवान् अत्र किं रप्रत्याहारः एव नास्ति। रप्रत्याहारस्य तत्र कल्पना दीक्षितस्य एव अस्ति। महाभाष्ये इदं नास्ति एव। एतद् मुनित्रयात् बहिर्भूतं कार्यम् अस्ति अस्य कस्य दीक्षितस्य इति प्रतिपादयति नागेशभट्टः। तं यदि पठिष्यन्ति तदा ज्ञास्यते कथम् एतद् मुनित्रयसिद्धान्तात् बहिर्भूतं वर्तते इति। परन्तु दीक्षितानुयायिनस्तु नैव एतत्तु मुनित्रयेण अभीप्सितमेव कार्यं दीक्षितेन कृतं वर्तते। साक्षात् रप्रत्याहारस्य सिद्धिः तत्र मुनित्रयेण, तत्रापि भाष्यकारेण पतञ्जलिना वा वार्तिककारेण वा न कृता स्यात् रप्रत्याहारस्य सिद्धिः। परन्तु तेषाम् अयमेव आशयः, तैः तत्र रप्रत्याहारः विवक्षितः अस्ति इति दीक्षितानुयायिनः कथयन्ति। परन्तु यदा भवतां श्रोतॄणां कदाचित् कौमुद्यादिकं पठित्वा स्तरः दार्ढ्यं प्राप्स्यति, व्याकरणस्तरः दार्ढ्यं प्राप्स्यति, ततः परं भवन्तः यदि शेखरग्रन्थः नाम लघुशब्देन्दुशेखरः इति नागेशभट्टेन विरचितः यः ग्रन्थः, तं ग्रन्थं यदि भवन्तः उद्घाट्य पश्यन्ति तर्हि तस्मिन् ग्रन्थे आमूलचूलतया रप्रत्याहारस्य दृढैः प्रामाण्यैः साक्षात् खण्डनं कृतं वर्तते। तत्र अन्याः युक्तयः प्रकटिताः वर्तन्ते, ताः युक्तयः मया पठिताः वर्तन्ते, परन्तु सद्यः न उच्यन्ते। कुतः? सः कश्चन प्रौढः विषयः, तत्र अन्येपि विषयाः अस्माभिः पूर्वं सूक्ष्मतया ज्ञातव्याः, ततः परं सः विषयः स्पष्टतां यास्यति। तर्हि रप्रत्याहारविषये नव्येषु एव तत्र मतभेदः अस्ति। भाष्ये तु तत्र रप्रत्याहारेण अपरः यः लवर्णः गृह्यमाणः वर्तते तवल्कारः इत्यादीनां रूपाणां सिद्ध्यर्थं, तस्य कृते तु उपायान्तरं तत्र उक्तं वर्तते। भाष्यकारेण तत्र लपरत्वं वक्ष्यामि इति वचनम् उक्तम् अस्ति। नाम उरण् रपरः इत्यत्र तवल्कारादीनां प्रयोगार्थं तत्र उरण रपरः उः अण रपरः इति यदुक्तं, तत्र रेफात् परे तत्र रपरः इत्येव न लपरत्वम् इत्यपि अहं पार्थक्येन अग्रे वदिष्यामि यदा तत्र तस्य प्रसङ्गः आगमिष्यति इति भाष्यकारेण उक्तम् अस्ति। भवतु।
एतेषां विषयाणां बीजं तत्र तत्र अस्माकं बुद्धौ अयं व्याख्या कः यां व्याख्यां वयं पठन्तः स्मः बालमनोरमां सः व्याख्याता अस्माकं बुद्धौ तानि बीजानि उत्पादयन् अग्रे गमिष्यति। पूर्णतया विषयमपि न स्थापयिष्यति, परन्तु इतोपि अधिकजिज्ञासावर्धनाय एवं अस्य शैली अस्ति। कुतः मया एषा व्याख्या तत्र पाठिता वर्तते, पूर्वम् अपि पठिता अपि वर्तते इति कृत्वा वदामि, मम परिचयः अस्ति इति कृत्वा उच्यते। सः तथा नाम अतीव बुद्धिमान् व्याख्याता। नाम कथञ्चित् तत्र अध्येता यः मम व्याख्यां पठिष्यति तस्य पूर्णतया स्पष्टता स्यात्, सः पूर्णतया स्पष्टताम् अवाप्य व्याकरणे पण्डितः सञ्जायेत, तत्र सम्बद्धान् अन्यान् अपि विषयान् सः ज्ञातुं यथा उत्सहेत् तथा सः तत्र उत्सहेत, तथा सः तत्र यत्नं करोति स्वकीये व्याख्यानग्रन्थे। अतः उक्तवान् शेखरग्रन्थे तु अयं रप्रत्याहारः खण्डितः वर्तते। किञ्च व्याख्यायाः प्रसङ्गः आरब्धः इति कृत्वा द्वित्राः अंशाः इतोपि उच्यन्ते। बालमनोरमा व्याख्या वासुदेवदीक्षितरचिता या वर्तते सा व्याख्या यद्यपि बालान् उद्दिश्य एव निर्मिता, संशयः नास्ति, परन्तु तत्र तत्र प्रौढविचारेषु लघुशब्देन्दुशेखरः इति ग्रन्थम् अथवा शब्देन्दुशेखरः इति ग्रन्थम् अनुसरति। अयं विषयः मया पूर्वमपि उक्तः अस्ति, परन्तु अत्र स्मार्यते तावदेव। शेखरग्रन्थम् अनुसरति एषा व्याख्या। तत्रापि सर्वत्रापि ये प्रौढाः विचाराः आगमिष्यन्ति भवन्तः चिन्तामेव मा कुर्वन्तु, निश्चयेन वयं तत्रापि धैर्येण समन्वयनं करिष्यामः। यश्च विषयः तत्समये न ज्ञातव्यः इति यदि भविष्यति तं विषयं अहं स्वयमेव वदिष्यामि यत् इतः पूर्वं भवद्भिः एते विचाराः तस्मिन् प्रकरणे ज्ञातव्याः सन्ति, तान् विचारान् पठित्वा पुनः अत्र आगत्य पठन् चेत् अयं विषयः स्पष्टतां यास्यति इति। अतः परन्तु तथापि मया यथा पूर्वमपि उक्तमेव 90% भागः अस्य ग्रन्थस्य बालान् उद्दिश्य एव सज्जीकृतः वर्तते। किञ्च बालमनोरमा इति व्याख्यायां बहुत्र अशुद्धयः अपि सन्ति। अहं कथयामि चेत् समग्रे अपि ग्रन्थे तत्र 2 or 3% सिद्धान्तेषु प्रतिशतद्वयं प्रतिशतत्रयं वा तत्र किञ्चित् सिद्धान्तेषु असङ्गतिः दृश्यते। परन्तु वस्तुतः अहं तु तत्र किं पश्यामि, सा असङ्गतिः तत्र विद्यमाना असङ्गतिः अथवा जाताः प्रमादाः ये वर्तन्ते व्याख्यातुः सकाशात्, ते प्रमादाः अपि अस्माकं लाभाय एव सन्ति। समीचीनं। वयं यदा प्रतिपङ्क्ति सूक्ष्मतया विचारान् कुर्वन्तः अग्रे गच्छामः तदा कदाचित् व्याख्यातुः पङ्क्तौ अस्माभिः दोषः यदि लक्ष्यते तर्हि सः दोषः अस्ति वा न वा इति ज्ञातुं यदि वयं प्रभवामः तर्हि तत्र चिन्तनीयम्, आम् इदानीं वयं तत्र सूक्ष्मतया अध्ययनं कुर्वन्तः स्मः, अस्माभिः च विषयः अवगम्यमानः अस्ति इति। अतः ते दोषाः यदि जाताः, बहवः न सन्ति, अतः चिन्तां मा कुर्वन्तु, बहवः न सन्ति, कतिपये सन्ति, परन्तु ते दोषाः अस्माकं स्वाध्यायः सम्यक् जायमानः अस्ति वा इति परिशीलनाय एव सन्ति इति मया एतावता अनुभवः प्राप्तः वर्तते। कदाचित् मम तु एवमपि भाति, व्याख्याता किञ्चित् तत्र ज्ञात्वा एव ताः पङ्क्तिः तत्र दोषवशात् लिखितवान् वा इति पश्यामः। अध्येतुः अपि तत्र किञ्चित् विरामः व्यायामः भवतु, बुद्धेः किञ्चित् शीर्षासनं भवतु, सः अपि चिन्तनं कुर्यात् इति। यद्यपि तथा न स्यात्, इदम् अहं विनोदाय कथयन्नस्मि, परन्तु ते मध्ये आगताः तादृशाः अंशाः अस्माकम् एव तत्र बुद्धिसामर्थ्यवर्धनाय अपि च पठितस्य शास्त्रस्य दार्ढ्याय भवन्ति इति अवगन्तव्यम्। अस्तु, ते के अंशाः क्व आगमिष्यन्ति इति अहं सूचयन् भविष्यामि। तत्र भवतामपि तत्र तथैव प्रवेशं कारयन् भविष्यामि।
ह्यः एव एकः विषयः यथा आगतः आसीत् उपदेशे किम् इदमस्थमुः इत्यादि विषये, तत्र मया तर्हि अग्रे इदमस्थमुः इति सूत्रं प्रति गत्वा तत्र सम्बन्धं संस्थाप्य कश्चन विचारः भवतां पुरतः उपस्थापितः आसीत्। तादृशाः विचाराः तत्र अग्रे आगमिष्यन्ति। भवतु। तर्हि शब्देन्दुशेखरे अयं रप्रत्याहारः खण्डितः। अस्तु, तत्र खण्डितः स्यान्नाम अपि च एकमितोपि शृण्वन्तु। तत्र खण्डितः सत्यं, परन्तु रप्रत्याहारः यः अत्र साधितः वर्तते तेन शास्त्रविरोधः तु कुत्रापि न जायते। नाम शब्दानां मर्यादा एव भवति। कृष्णर्धिः तवल्कारः इत्यादीनां प्रयोगाणां सिद्धिरेव तेन जायते। तत्र अपायः तु नास्ति, परन्तु तत्र मुनित्रयसम्मतता नास्ति इति नागेशेन तत्र विविधाभिः युक्तिभिः प्रतिपादितम् अस्ति। तद्वयं कालक्रमेण ज्ञास्यामः। भवतु नाम अग्रे कथयति। ननु इत्यतः आरब्धा अग्रिमा अवतरणिका, अग्रिमः विषयः इतः आरभ्यते। अहं सारल्येन अधुनैव तं विषयं भवतां बुद्धौ उपस्थापयामि 2-3 वाक्यैः। इदानीम् अग्रिमं विषयं वयं पठिष्यामः यत् प्रत्याहारेषु इत् संज्ञकवर्णानां ग्रहणं न भवति। अण इति उच्चारिते सति तत्र अ इ उ इति वर्णत्रयमेव गृह्यते। ण इति वर्णः न गृह्यते, परन्तु तत्र किं विनिगमकं, किं सूत्रं, किं प्रमाणं तत्र वर्तते इति अस्मिन् विषये अग्रे चर्चयिष्यते। अस्मिन्नेव च विषये तत्र अवतरणिका उपनिबध्यमाना वर्तते। व्याख्यात्रा किं कथ्यमानमस्ति तत् पश्यन्तु। ननु आदिरन्त्येन इति सूत्रे मध्यगानाम् आदेश्च संज्ञा इति स्थितम्। एवं किल? आदिरन्तेन सहेता, एवं खलु? तेन मध्यगाः ये वर्तन्ते ते, अपि च यः आदिः वर्तते सः, एतेषाम् एव तत्र संज्ञा भवति। का संज्ञा? नाम तत्र तेषामेव तत्र बोधः भवति, अवगमनं भवति। अण इति संज्ञया, अण इति प्रत्याहारद्वारा इत्यर्थः। एवं खलु? संज्ञा इत्यस्य अत्र अवगमनम् इत्यपि अर्थः कर्तुं शक्नुमः। आदिरन्तेन इति सूत्रे मध्यगानाम् आदेश्च संज्ञा, नाम सम्यक्तया ज्ञानं जायते अथवा तेषामेव ग्रहणं भवति, न तु ण इति वर्णस्य ग्रहणं भवति इति स्थितम् इति अस्माभिः पूर्वं पठितम्। एवञ्च अजादिप्रत्याहारेषु, नाम तादृशाः प्रत्याहाराः येषाम् आदौ तत्र अच् वर्तते। कथयति अग्रे। अजादिप्रत्याहारेषु संज्ञाकोटिप्रविष्टानां, नैव अच् आदौ इति व्याख्यानं न कर्तव्यं। कस्य? अजादि इत्यस्य। अस्यां पङ्क्तौ नाम अच् इत्यादयः ये प्रत्याहाराः ते, एवं रीत्या अवगन्तव्यम्। अच् अक् अल् अक् हल् इत्यादयः ये केऽपि सन्ति। अजादिप्रत्याहारेषु संज्ञाकोटिप्रविष्टानाम् अन्त्यानाम् इतां ग्रहणाभावेऽपि णकारादीनाम् अपि मध्यगत्व अविशेषात् ग्रहणं स्यात् इति। समीचीनं। पङ्क्तिं पश्यन्तु। अजादिप्रत्याहारेषु, नाम अच् अकल् इत्यादयः ये प्रत्याहाराः सन्ति, संज्ञाकोटिप्रविष्टानां, नाम संज्ञा, नाम प्रत्याहारसंज्ञा या वर्तते, अण इति कश्चन प्रत्याहारः वर्तते। अतः प्रत्याहाराख्या काचित् सा संज्ञा वर्तते। तस्याः या वर्तते कोटिः, कोटिः अर्थात् यः प्रकारः वर्तते, तस्मिन् प्रकारे अथवा तस्यां संज्ञाकोटौ प्रविष्टानां, नाम प्रविष्टवन्तः सन्ति ये, तेषां, केषाम्? अन्त्यानां, नाम अन्तिमानां वर्णानाम्, अन्त्यानामपि केषाम्? इतां, नाम अन्तिम इत्संज्ञकाः वर्णाः सन्ति ये, तेषां ग्रहणाभावे अपि, नाम तेषां ग्रहणस्य अभावे सति अपि णकारादीनाम् अपि
ये णकारादयः सन्ति नाम ते एव के अयुण् इत्यत्र ण ऋक् इत्यत्र क ते णकारादीनामपि मध्यगत्व अविशेषात् ग्रहणं स्यात् इति। नाम मध्यगाः तत्र अपेक्षिताः वर्तन्ते इति सत्यं, परन्तु मध्यगत्वे तेषाम् अविशेषः वर्तते। मध्यगत्वाः स्वीकार्याः तेन स्वीकार्याः इत्यत्र कश्चन विशेषः नास्ति। यद्यपि अस्माभिः पूर्वमुक्तं किं यत् अन्त्यस्य अप्राधान्यात् तत्र ग्रहणं न भवति, सहयुक्ते प्रधाने इत्यादि इत्यादि नियमान् उपस्थाप्य अप्रधानत्वं भवति, अप्रधानत्वात् तस्य परिगणनं न भवति चेत् तथा यद्यपि पूर्वम् उक्तं, परन्तु सः तादृशे वचने विनिगमकं किं, प्रमाणं किम्? एकं सहयुक्ते प्रधाने इति सूत्रम् आदाय तत्र अन्त्येन नाम अन्त्यस्य तत्र नाम तत्र अप्रधानवाचकात् तत्र तृतीया विभक्तिः भवति, अतः अत्रापि तृतीया विभक्तिः अस्ति अन्त्येन इता इति कृत्वा तस्य ग्रहणं न भविष्यति इति तादृशव्याख्याने तत्र विनिगमकं किं, किमपि विनिगमकं खलु तत्र कथनीयं भवति। अतः एव अत्र कथयन् अस्ति णकारादीनामपि मध्यगत्व अविशेषात् खलु। ते मध्यगाः न सन्ति इत्यत्र नास्ति यः कोऽपि विषयः, नास्ति यः कोऽपि विशेषः। ते मध्यगाः न सन्ति, तर्हि मध्यगाः न सन्ति इति कृत्वा तेषां प्रत्याहारे ग्रहणं न स्यात् इति तु कथयितुं न शक्नुमः खलु। कुतः ते त्यज्यन्ते? तेषां त्यागे किं प्रमाणं, किं विनिगमकम् इत्यत्र किमपि ऋषिवचनमस्ति वा, काचित् दृढा युक्तिः अस्ति वा? केवल अप्रधानत्वेनैव तस्य परित्यागः इति कथं युज्येत? पुत्रेण सह आगतः पिता इत्यत्र पुत्रः अप्रधानः भवति, पिता गौणः, पिता मुख्यः भवति। अतः अप्रधाने तत्र सः इत्यस्य योगे सति तृतीया विभक्तिः भवति। अप्रधाने पुत्र इति अप्रधानः, अतः ततः तृतीया पुत्रेण इत्युच्यते। तर्हि पितुः प्राधान्यं तत्र यदि अस्ति, तर्हि पितुः तत्र आगमनेन किं पुत्रस्य आगमनं नास्ति वा? पुत्रस्यापि आगमनं भवत्येव। तद्वत् प्रकृते पुत्रः तत्र अप्रधानः स्यान्नाम, परन्तु तस्मिन् समये तत्र तस्मिन् स्थले पुत्रस्यापि आगमनं तु जातमेव वर्तते। तत्र पुत्रः गौणत्वात् त्यज्यते, सः नास्ति एव, तस्य आगमनक्रियायां ग्रहणमेव न भविष्यति इत्यत्र किं विनिगमनं भोः? प्रकृतेपि तथैव। यदि तत्र ण अन्तिमः ऐउण् इत्यत्र ण इति अन्तिमः यः वर्णः वर्तते, तस्य अन्त्यस्य वर्णस्य गौणत्वं स्यान्नाम, परन्तु तस्य तत्र अन्तर्भावः एव न स्यात् अण इति समुदाये इत्यत्र किं विनिगमकं भो इति। अतः कथयन्नस्ति णकारादीनामपि मध्यगत्व अविशेषात् ग्रहणं स्यात्। नाम णकारादीनाम् इतु संज्ञकानामपि तत्र संज्ञाकोटिप्रविष्टानां ग्रहणं स्यात्। संज्ञाकोटिप्रविष्टाः के सन्ति? एते इत् संज्ञकाः वर्णाः अण क च इत्यादयः। संज्ञका अण अच् अक् अल् इत्यादयः प्रत्याहाराख्याः संज्ञाः, तेषु येषामपि ग्रहणं स्यात् इति कथयति। ततश्च रलयोः संज्ञा इति पूर्वग्रन्थे नाम अत्र उपरि यदुक्तं वर्तते किं लणसूत्रस्थ अवर्णेन सह उच्चार्यमाणः रेफः रलयोः संज्ञा नाम रप्रत्याहारः रलयोः संज्ञा भवति। यथा अणप्रत्याहारः अ इ उ इति एतेषां वर्णानां संज्ञा भवति, तद्वदेव रप्रत्याहारः यः अस्ति सः केवलयोः रलयोः एव संज्ञा न भविष्यति, यत् पूर्वमुक्तं वर्तते। पूर्वग्रन्थे नाम पूर्वस्मिन् वाक्ये अत्रैव उपरि, तस्य अत्र ग्रन्थ इति व्यवहारः कृतः वर्तते व्याख्यात्रा। तत् किमुक्तं? ततश्च रलयोः संज्ञा इति पूर्वग्रन्थे रलयोः इति न्यूनं, नाम तत्र केवलयोः रलयोः एव तत्र ग्रहणं न्यूनम् अस्ति। तत्र इतोपि एकः वर्णः योजनीयः। कः? सः अ इति वर्णः। सः कः?
लकारोत्तरवर्ती यः अ इति वर्णः वर्तते इत् संज्ञकः इति कथयति अग्रे। टकारस्यापि मध्यगत्वेन ग्राह्यत्वात् इत्यत आह। किञ्च लकारोत्तरवर्ती अ अपि ग्राह्यः कुतः? यतः तत्र मानाभावे अथवा प्रयोजनाभावे, न प्रयोजनं यद्यपि अस्ति तत् प्रयोजनमग्रे ज्ञास्यते, नाम प्रयोजनाभावे, नाम प्रत्याहारेषु इतामपि ग्रहणं तत्र भवति वा न वा भवति इति एतावता वचनं न ज्ञातम् अस्ति अस्माभिः, अथवा एतावता सा युक्तिः अस्ति अपि वा न वा वयं न जानीमः। अतः कुतः तत्र प्रत्याहारे इत्संज्ञकाः अपि न गृह्येरन्, तेषामपि ग्रहणं भवतु खलु, एवं किल। अतः अत्र प्रकृते इत्संज्ञकस्य ग्रहणं भवति इत्येकम्, अपि च तत्र मध्यस्थाः सन्ति ये वर्णाः, तत्र हयवरट् इत्यत्र रेफानन्तरं यः वर्तते ट इति वर्णः, रेफानन्तरं यद्यपि अकारः वर्तते परन्तु सः अकारः तत्र उच्चारणार्थः वर्तते। टकारस्तु इत्संज्ञकः वर्तते खलु, इत्संज्ञकस्य तत्र निवृत्तिः भविष्यति, एवं खलु। अतः प्रकृते तत्र मध्यगानाम् अविशेषतया मध्यस्थवर्णत्वेन तत्र टकारस्यापि ग्रहणं भविष्यति। अस्तु, अन्त्यस्य वर्णस्य तु कथञ्चित् निवृत्तिः स्यादपि, यथा भवता उक्तं वर्तते, नाम एषः अस्माकं कश्चन सिद्धान्तः वर्तते, यः अप्रधानत्वात् अन्त्यः इत्संज्ञकः वर्णः त्यज्यते, परन्तु तत्तु अन्त्यस्य विषये खलु। पुनः तत्र पूर्वपक्षी तत्र समाधाता पुनः कथयति, समाधाता अपि पूर्वपक्षे विद्यमानः यः समाधाता वर्तते सः पुनः कथयेत् यत् भोः प्रकृते तत्र अन्त्यस्य निवृत्तिः भवति सत्यं, सः गौणः वर्तते इति कृत्वा सहयुक्ते प्रधाने इत्यनेन भवद्भिः उच्यते। अस्तु, तस्य निवृत्तिः भवतु नाम, परन्तु मध्यस्थः यः इत्संज्ञकः वर्तते तस्य तु निवृत्तिः भवितुं नार्हति खलु। तर्हि हयवरट् इत्यत्र रेफादारभ्य लण् इत्यत्र लकारोत्तरवर्ती अकारः यः वर्तते, यः प्रत्याहारः आश्रितः, तत्र अकारस्य तु निवृत्तिः भवतु नाम, अङ्गीकुर्मः कथञ्चित् एकक्षणाय यदि अङ्गीकुर्मः चेदपि, यद् अस्तु भवता सहयुक्ते प्रधाने इत्यत्र उक्ता युक्तिः अत्र आश्रीयते, तां युक्तिम् अत्र अङ्गीकुर्मः चेदपि क्षणाय, तथापि अत्र मध्यगाः ये वर्तन्ते, मध्यगः यः वर्णः वर्तते अत्र हय र प्रत्याहारे, सः तु अन्त्यः नास्ति खलु, सः तु अन्त्यः इत्संज्ञकः नास्ति खलु। ट इति वर्णः, रट् इत्यत्र हयवरट् इत्यत्र ट इति वर्णः तु अन्त्यः नास्ति। अतः तस्य तु भवता सहयुक्ते प्रधाने इति युक्तिम् आदाय तत्र निवारणं कर्तुं न शक्यते, सः तु मध्यस्थः अत्र उपस्थितः एव खलु भवति। अतः तस्यापि अत्र प्रत्याहारे ग्रहणं स्यादेव। अतः अत्र कथितवान् किं, पश्यन्तु पुनः तां पङ्क्तिं पठन्नस्मि। ततश्च रलयोः संज्ञा इति पूर्वग्रन्थे नाम मूले रलयोः इति न्यूनं टकारस्यापि मध्यगत्वेन ग्राह्यत्वादित्यत आह। नाम टकारः अपि तत्र मध्ये भवेत्, अन्त्यस्य तु भवतु त्यागः भवद्भिः एवम् उक्त्वा क्रियते, यत् सहयुक्ते अप्रधाने इति। अप्रधान तत्र अन्त्येन इत्यत्र तृतीया विभक्तिः भवति, अतः तया तृतीयया अप्रधाने सा तृतीया विधीयते। सूत्रे अपि आदिरन्त्येन सहेता, अन्त्येन इता इति तत्र तृतीयान्ततया अप्रधाने तत्र तृतीया भवति, अतः तस्य त्यागः कृतः अन्त्यस्य। परन्तु सः तु अन्त्यस्य त्यागः कृतः, मध्यस्थस्य कथं त्यागः करिष्यते इति वदतु, इति मम कृते सूचयतु इति वदति। इति तु रप्रत्याहारविषये एवमेव अन्यत्रापि प्रत्याहारं स्वीकुर्वन्तु। किम् अच्, अयोण् इत्यस्य अकारादारभ्य अच् इत्यस्य चकारं यावत् एकः प्रत्याहारः, तस्य नाम अच् इति। समीचीनम्। इदानीं तत्र आद्यः कः, अन्त्यः कः, च। अन्त्यस्य तु ग्रहणं न कुर्मः। अस्तु, कुतः? भवद्भिः पूर्वं युक्तिः दर्शिता, सः युक्ते प्रधाने। सा युक्तिः मन्ये भवतां किञ्चित् वा बुद्धौ स्पष्टा स्यात्, यदा अस्माभिः पठिता आसीत् गतेषु पाठेषु।
ततः अत्रापि स्पष्टता भविष्यति। न भविष्यति चेत् सद्यः त्यजन्तु। अत्र यः विषयः चलति तमेव विषयं प्राधान्येन गृह्णन्तु। अत्र कः विषयः चलति? मध्यस्थाः ये सन्ति, अन्ये ये अन्त्याः, नाम तत्प्रत्याहारसमुदाये ये अन्त्याः न वर्तन्ते। अच् इत्यस्मिन् प्रत्याहारे अय्युण इत्यस्य ण इति संज्ञकः वर्णः क्व अन्त्यः वर्तते? नास्ति खलु, सः तु मध्ये अस्ति, मध्यगः वर्तते। ऋक् इत्यस्य क इति वर्णः अन्त्यः नास्ति खलु, सः तु मध्यस्थः वर्तते। एयोङ् इत्यत्र विद्यमानः यः ङ वर्णः वर्तते सः तु अन्त्यः नास्ति, सः तु मध्यस्थः वर्तते। अतः एते अपि प्रत्याहारे कुतः न परिगण्यन्ते? इमे अपि परिगण्येरन् खलु, एतेषामपि परिगणना कर्तव्या खलु इति विचारः अत्र आरब्धः वर्तते। अतः एषः पूर्वपक्षः एतावत्पर्यन्तं सावधानतया बुद्धौ स्थापनीयः। ततः परम् अग्रिमस्य विचारस्यापि स्पष्टीकरणं भवति। अग्रे किमुक्तं तत् पश्यन्तु। प्रत्याहारेषु इतां न ग्रहणं। समाधानमिदमुच्यमानमस्ति अग्रे। भोः, सत्यं भवता आक्षिप्यते मध्य, नाम यत्र कस्मिंश्चित् प्रत्याहारे अन्त्यस्य तु अस्तु त्यागः कथञ्चित् क्रियते इति भवद्भिः पूर्वं सिद्धान्तः उक्तः, युक्तिः प्रदर्शिता, परन्तु मध्यस्थाः ये सन्ति इतसंज्ञकाः, येषां तत्र हलन्त्यम् इत्यनेन इतसंज्ञा कृता वर्तते, अयोण् इत्यत्र ण, ऋलृक् इत्यत्र क, तेन गृहीताः भवन्ति प्रत्याहारे इत्यत्र किं विनिगमकम्? तथा चेत् र प्रत्याहारेपि वर्णत्रयं स्यात् यदि तेपि गृहीताः स्युः। कः? र, अ, र, ल, अपि च र अनन्तरं कः अस्ति? ट, हयवरट्, रट्, र, ट, ल, रटल, एते त्रयः वर्णाः र प्रत्याहारे स्युः। परन्तु तथा न भवति, तत्र वर्णद्वयमेव गृह्यते। अपि च अच् इत्यादिषु प्रत्याहारेषु तत्र ण, क, ङ, अर्थात् अयोण् इत्यस्य ण, ऋलृक् इत्यस्य क, एयोङ् इत्यस्य ङ तत्र न गृह्यते। समीचीनम्। अय्यौच् इत्यस्य च तु न गृह्यते एव। अतः तत्र उच्यते प्रत्याहारेषु इतां न ग्रहणं, नाम प्रत्याहाराः ये सन्ति तेषु इत्संज्ञकस्य ग्रहणं न भवति। सः अन्त्यः भवतु वा मध्यस्थः भवतु वा, क्वापि विद्यमानः इत्संज्ञकः वर्णः वर्तते, तस्य प्रत्याहारे ग्रहणं न भवति। यद्यपि सर्वे अपि इत्संज्ञकाः वर्णाः चतुर्दशसु सूत्रेषु अन्त्याः एव वर्तन्ते, अन्तिमाः एव ते वर्णाः वर्तन्ते, परन्तु एकत्र दीक्षितमतानुसारेण लणसूत्रे लकारोत्तरवर्ती अकारः अपि तत्र इत्संज्ञकः वर्तते। कुतः? र प्रत्याहारस्य सिद्ध्यर्थं तद् अपेक्षितम् इति कृत्वा। समीचीनम्। अस्तु। तर्हि समाधानम् उक्तमस्ति। प्रत्याहारेषु इतां न ग्रहणं, नाम प्रत्याहारेषु इतवसंज्ञकानां ग्रहणं न भवति इति। अग्रे तदेव कथयति। अस्याः पङ्क्तेः व्याख्यानं कुर्वन् अग्रे कथयन्नस्ति अग्रिमपृष्ठे। किं कथयति? प्रत्याहारेषु अजादिसंज्ञादिषु मध्यवर्तीनाम् अपि इतां न ग्रहणम् इत्यर्थः। अपि इत्यनेन किं ग्राह्यम्? अस्यां पङ्क्तौ यः अपि इति शब्दः आगतः तेन किम् अवगन्तव्यं? नाम अन्त्याः सन्ति तेषाम् अपि ग्रहणं न भवति, मध्यस्थाः ये सन्ति तेषाम् अपि ग्रहणं न भवति। उभयविध इतसंज्ञकानां ग्रहणं तत्र न भवति इति अत्र अर्थः वर्तते, तत्र व्याख्यातुः ग्रन्थस्य पङ्क्तेः अयमर्थः वर्तते। अस्तु, किम् एतेन वचनेन पर्याप्तं वा? केन? प्रत्याहारेषु इतां न ग्रहणं वर्तते, इतां ग्रहणं न भवति इति एतद्वचनं यदुक्तं मूले, प्रत्याहारेषु इतां न ग्रहणम्, एतेन पर्याप्तं वा? न, सुतरां पर्याप्तं न। कुतः न पर्याप्तं? यतोहि क्वत्यमिदं वचनं, केन उक्तं, कथं प्रतिपादितं, का युक्तिः? प्रमाणं दीयताम् इति चेत् प्रमाणं तर्हि श्रूयताम्। अग्रे उच्यते कुतः इत्यत आह, नाम प्रत्याहारेषु तत्र इतसंज्ञकानां ग्रहणं कुतो न भवति इति चेत् कथयति, तत्र युक्तिं प्रदर्शयति। किमाह इति चेत्
अनुनासिक इत्यादि निर्देशादिति। नाम अनुनासिकः तन्मूले उक्तम् अनुनासिकः इत्यादि निर्देशात्। अनुनासिकः इति निर्देशद्वारा सः निर्देशः केन कृतः भोः इति चेत् सः निर्देशः सूत्रकारेण एव कृतः वर्तते। तथा वा? सूत्रकारेण कथं कृतः वर्तते, क्व कृतः वर्तते इति चेत् पठतु सूत्रं किम्? उपदेशे जनुनासिक इति। तत्र अनुनासिकः इति प्रयोगः प्रयुक्तः। अतः तत्र अनुनासिकः इति यः प्रयोगः कृतः वर्तते सः प्रयोगः एव ज्ञापयति यत् प्रत्याहारेषु इतसंज्ञकानां वर्णानां ग्रहणं न भवति इति। इदानीं भवतां मनसि संशयः स्यात्। कः संशयः इति चेत् भोः प्रत्याहारेषु इतसंज्ञकानां वर्णानां ग्रहणं न भवति इति एतस्य वचनस्य कथनाय अथवा अतः एतस्य सिद्धान्तस्य प्रतिपादनाय केवलः अनुनासिक इति शब्दः कथं तत्र कारणं भवति अथवा सः निर्देशः कथं भवितुम् अर्हति इति तत्तु अचिरेण स्पष्टीकरिष्यते। शङ्का तु बुद्धौ स्थापनीया। पूर्वपक्षः एव एतावता बुद्धौ अस्ति। उत्तरपक्षत्वेन तस्य तु समाधानं कर्तव्यं वर्तते। उत्तरपक्षं यद्यपि आरब्धं वर्तते, समाधानं यद्यपि आरब्धं वर्तते, परन्तु पूर्णतया स्पष्टता तत्र भविष्यति किञ्चित् अग्रे इतोपि प्रक्रियागतं क्रमं श्रुत्वा एव। समीचीनं। तर्हि किं कथयति? अनुनासिकः इत्यादि निर्देशात्। नाम अनुनासिकः इति प्रयुक्तः वर्तते तत्र शब्दः केन? सूत्रकारेण एव। तत् सः प्रयोगः एव अत्र ज्ञापकः भवति यत् प्रत्याहारेषु इतसंज्ञकवर्णानां ग्रहणं न भवति। अग्रे व्याख्याता किं कथयन्नस्ति तत् पश्यामः। यद्यपि अस्य प्रत्याहारेषु इतान्नग्रहणम् इत्यस्य व्याख्यानं तत्र अचिरेण एव करिष्यति, परन्तु तत्र एकः विषयः इतोपि उच्यमानः वर्तते तेन। किम्? आदिना, नाम आदि इति शब्दद्वारा। आदिशब्दः कुत्र पठितः इति चेत् मूले पठितः। मूले क्व? मूले पश्यन्तु, अनुनासिक इत्यादि निर्देशात् इति। अनुनासिक इत्यस्य निर्देशद्वारा अयं सिद्धान्तः किमुक्तम्? अनुनासिक इत्यादि निर्देशद्वारा प्रत्याहारेषु इतां ग्रहणं न भवति। परन्तु ततः अग्रे या पङ्क्तिः उक्ता, का पङ्क्तिः उक्ता? आदि क्षन्तव्यः विषयः प्रचलति स्म आदि इति शब्दविषये। पुनः आगच्छामि तत्रैव। आदिना एवं रीत्या अग्रिमा पङ्क्तिः आरब्धः वर्तते खलु। आदिना इति क्व पठितम्? आदिशब्दः क्व पठितः इति चेत् उपरि पङ्क्तौ पश्यन्तु, अनुनासिकः इत्यादि निर्देशात्। इत्यादि इत्यादि इत्यत्र आदि इति पठितः। तेन आदिद्वारा किम् अन्येपि निर्देशाः सन्ति वा इति ज्ञायते। सन्ति एव। तर्हि आदिद्वारा तत्र अन्ये के निर्देशाः ग्राह्याः इति चेत् तत् कथयन् अस्ति अत्र मूले। आदिना त्रिषि मृषिकृषेः काश्यपस्य इत्यादि सङ्ग्रहः। त्रिषि मृषिकृषेः काश्यपस्य इति एकं सूत्रमेव वर्तते। एवं किल? सूत्रकारेण एव तद् उक्तं वर्तते। अतः तत्र त्रिषिमृषिकृषेः काश्यपस्य इति सूत्रं प्रत्याहारेषु इतां न ग्रहणं भवति इति सिद्धान्तज्ञापनाय कथं निर्देशभूतं भवति पश्चात् वदिष्यामि। आदौ तु अनुनासिकः इति यत् पदं वर्तते तत्पदं प्रत्याहारेषु इतां ग्रहणं न भवति इति सिद्धान्तज्ञापनाय कथं ज्ञापकं भवति इति अस्माभिः विचार्यमाणम् अस्ति। तदेव अग्रे कथयन्नस्ति व्याख्याता। कथं निर्देशः उक्तार्थे हेतुः? उक्तः कः अर्थः अत्र? प्रत्याहारेषु इतां ग्रहणं न भवति इति यः अर्थः उक्तः, इति यः सिद्धान्तः उक्तः वर्तते, तत्र अनुनासिकः इति निर्देशः कथं भवति? अपि च त्रिषिमृषिकृषेः काश्यपस्य इत्यपि निर्देशः कथं भवति? न निर्देशः न, इत्यपि हेतुः कथं भवति? कारणं कथं भवति? प्रत्याहारेषु इतसंज्ञकानां वर्णानां ग्रहणं न भवतु
तदर्थम् अनुनासिकः इति कथं तत्र कारणीभूतः, कथं तस्य कारणत्वं वर्तते, कथम् अनुनासिकः इति केवलम् एकं पदं तत्र इतसंज्ञकानां प्रत्याहारेषु अन्तर्भावः न भवति इति सिद्धान्तस्य कथं प्रतिपादनं करोति इति चेत् तत् पृच्छति व्याख्याता, कथम् अयं निर्देशः उक्तार्थे हेतुः इति चेत् इत्यतः आह, किम् आह, न हीति मूले पश्यन्तु, न ह्यत्र ककारे परे अच् कार्यं दृश्यते इत्युच्यते। न हि अत्र, अत्र नाम क्व, अत्र नाम अनुनासिकः इत्यत्र, अनुनासिकः इत्यस्मिन् प्रयोगे अच् कार्यं न दृश्यते, अच् कार्यं यदस्ति तत् कार्यं प्रकृते, तस्य कार्यस्य प्रकृते दर्शनं न भवति इत्युच्यते। तस्यापि इदानीम् अस्य अपि वचनस्य अग्रे व्याख्यानं कुर्वन्नस्ति, इतोपि सूक्ष्मतया सरलतया च कथयति अग्रे। अत्र अनुनासिकशब्देन, उपदेशे अनुनासिक इत्यत्र यः अनुनासिक इति शब्दः पठितः, तत्र तस्मिन् शब्दे ककारे परे, क्व अस्ति ककारः अनुनासिकशब्दे, आनुपूर्वं यदि पश्यामः तत्र नु न इत्यत्र यः न वर्णः वर्तते, न इत्यत्र न इत्यस्मात् परः कः वर्तते, सि, ततः वर्तते क, अतः आनुपूर्वं यदि कथयामि अ न उ न आ स इ क अ इति, अत्र सि इत्यत्र यः अस्ति इकारः, तस्मात् परः कः वर्तते, क वर्णः वर्तते, नासिकः इति। अनुनासिक इति यदा उच्चारयामः तदा अस्य इकारस्य अस्मात् इ इति शब्दात् परः तत्र क इति शब्दः अस्ति, क इति वर्णः वर्तते, इ इति वर्णात् परः क इति वर्णः वर्तते, तत् कथयति। अत्र अनुनासिकशब्दे ककारे परे इकारस्य अच्पर्युक्तं कार्यम् इको यणचि इति यणादेशः न दृश्यते हि इति योजना इति। आशयः नावगतश्चेत् बोधयामि। अनुनासिक इत्यस्मिन् शब्दे अनुनासिक सकारात् परः अस्ति इकारः, ततः परः अस्ति क इति वर्णः, समीचीनं। तस्मात् क वर्णात् परः वर्तते इकारः, अथवा इकारात् परः वर्तते ककारः इति उभयतः अपि यदि कथयामि विषयः तु समानः एव वर्तते, विषये तत्र भेदः नास्ति, एवं किल। अतः तत्र चिन्तयन्तु, यदि प्रत्याहारेषु इतसंज्ञकानां वर्णानामपि ग्रहणं स्यात् तर्हि अच् इत्यस्मिन् प्रत्याहारे मध्यस्थाः ये सन्ति इतसंज्ञकाः वर्णाः तेषामपि ग्रहणं स्यात्। यथा अयुण् इत्यस्य अ इति वर्णादारभ्य तत्र अयौच् इत्यस्य सूत्रस्य च इति वर्णं यावत् यः प्रत्याहारः भवति सः अच् इति उच्यते। यदि मध्यस्थानां तत्र ग्रहणं स्यात् इति चिन्तयन्तु, तर्हि तु ऋलृक् इत्यस्य ककारः अपि तस्मिन् अच् प्रत्याहारे अन्तर्भवति खलु, एवं किल। तर्हि अच् प्रत्याहारः नाम तत्र क इति वर्णः अपि अस्ति, समीचीनं। तर्हि क इति वर्णस्यापि यदि तत्र अच् इति संज्ञा स्यात्, नाम अच् प्रत्याहारे क ऋलृक् इत्यस्य क इति वर्णः अपि यदि परिगण्येत, तर्हि अनुनासिक इत्यत्र विद्यमानः यः इकारोत्तरवर्ती क इति वर्णः, तस्य वर्णस्यापि का संज्ञा स्यात् चेत् तस्य वर्णस्यापि अच् इति संज्ञा स्यात्। कुतः? अच् प्रत्याहारे सः अन्तर्भवति इति कृत्वा। तर्हि तस्यापि यदि अच् इति संज्ञा स्यात् तर्हि झटिति इको यणचि इति सूत्रम् अत्र प्रवर्तेत। क्व? अनुनासिक इत्यस्मिन् प्रयोगे एव इको यणचि इत्यस्य प्रयोजनं स्यात् इति, एवं खलु। तर्हि इको यणचि इति
सूत्रं किं वदति? इकः स्थाने यण् स्यात् अचि परतः। तर्हि अनुनासिक इत्यत्र सकारोत्तरवर्ती यः इकारः तस्य स्थाने यण् इति स्यात्। यणादेशात् तत्र कुतः यथा अग्रे अच् अस्ति, ककारः इदानीम् अचि परिगण्यते। यदि एषः सिद्धान्तः स्वीक्रियते, कः तत्र मध्यस्थाः इति संज्ञकाः अपि यदि प्रत्याहारेषु अन्तर्भवन्ति तर्हि। अतः किं कथितवान् व्याख्याता? इको यणचिति यणादेशः न दृश्यते। यणादेशः तु न दृश्यते, अत्र अनुनासिक इत्येव दृश्यते खलु। यदि अत्रैव समाधानम् अस्ति, यदि प्रत्याहारेषु इतसंज्ञकानां वर्णानां ग्रहणम् अभीष्टं स्यात् सूत्रकारस्य, तर्हि अच् इत्यस्मिन् प्रत्याहारे तत्र ऋलृक् इत्यस्य क वर्णः अपि गृहीतः स्यात्, अयोण् इत्यस्य ण वर्णः अपि गृहीतः स्यात्। ततः एतस्य ककारस्यापि तत्र अच्त्वं सम्पद्येत्। अच्त्वं यदि अस्य ककारस्य स्यात् तर्हि तु अनुनासिक इत्यत्र इको यणचि इत्यस्य प्रवृत्त्यर्थं कोऽपि क्लेशः एव न स्यात्, परन्तु तथा तु न दृश्यते खलु। ककारे परे अत्र अच्कार्यमेव न दृश्यते। अच्कार्यं किम्? अचः स्थाने कार्यम् अच् कार्यं। तत् किं? तत्र अचि परतः विधीयमानं कार्यम् अच् कार्यं। तत्र अचि परतः इकः स्थाने यण् इति कार्यमेव अच् कार्यम् अस्ति। समीचीनम्। अतः अचि परतः अज्रूपः यः वर्तते इक्, तस्य इकः स्थाने इक् प्रत्याहारः इक् प्रत्याहारस्य अचि अन्तर्भवति खलु। अतः इक् इत्यस्य इकारः तत्र यः वर्तते सः यणं प्राप्नोति, यणसन्धिं प्राप्नोति। तर्हि यणसन्धिः यदि स्यात् तर्हि पाणिनिः अत्र यणसन्धिम् अवश्यं कुर्यात्, परन्तु सः तु यणसन्धिं न कृतवान्। सः तु अनुनासिकः इति एतावन्तमेव प्रयोगं कृतवान् वर्तते। अतः कथम् अत्र सङ्गतिः इति चेत् एषा एव सङ्गतिः अस्ति। यदि प्रत्याहारेषु इतां ग्रहणं कर्तव्यम् इति अभीष्टं स्यात् तर्हि अनुनासिकः इत्यत्र विद्यमानः क इति वर्णः अस्ति, तस्य क इति वर्णस्यापि तत्र अच्त्वं स्यात्। अच्त्वात् तत्र इको यणचि इत्यस्य प्रवृत्त्या अनुनासिक इत्यत्र सकारोत्तरवर्तीयः इकारः स्यात्, तस्य स्थाने यण् स्यात्। परन्तु तथा तु सूत्रकारस्य सूत्रे न दृश्यते। अनुनासिक इत्येव प्रयोगः दृश्यते। तत्र इकारः तथैव अस्ति, तस्य स्थाने यत्किमपि यणकार्यं न जातं वर्तते इति। तदेव उक्तवान् यत् इको यणचि इति यणादेशः न दृश्यते हि इति योजना। मूले हि इति उक्तं खलु, न हि अत्र परे ककारे परे अच् कार्यं दृश्यते। नाम ककारः अत्र यदि परतः वर्तते तर्हि अत्र अच् कार्यं न दृश्यते इत्यर्थः। समीचीनम्। अग्रे किं कथयति? नाम यदि अच् कार्यं स्यात् तर्हि किं स्यात्? नाम यण् इकः स्थाने यण् यदि स्यात् तर्हि किं स्यात् इति कथयति अग्रे। किम्? यदि हि अजादिप्रत्याहारेषु इतामपि ग्रहणं स्यात् तर्हि अच् प्रत्याहारे ऋलृक् इति ककारस्यापि प्रविष्टत्वेन अच्त्वात् तस्मिन् परे इकारस्य इको यणचि इति यणादेशे लोपो व्योर्वलि इति लोपे अनुनास्क इति स्यात्। इकारो न श्रूयेत श्रूयते च। एवं खलु। तदेव यदि प्रत्याहारेषु मध्यगानाम् इतसंज्ञकानां वर्णानां यदि ग्रहणं स्यात् तर्हि का अनिष्टता स्यात् इति चिन्तयन्तु एकस्मिन् क्षणाय। अत्र प्रत्याहारेषु इतसंज्ञकानां ग्रहणं भवति, तर्हि अनुनासिक ककारः ऋलृक् इत्यत्र विद्यमानः ककारः अच् प्रत्याहारे अन्तर्भूतः। स एव ककारः अत्रापि वर्तते, यतः अस्यैव निर्देशः खलु तेन क्रियते यदि प्रत्याहारेषु तस्य ग्रहणं जातं खलु। सः एव ककारः अनुनासिक इत्यत्र वर्तते। तर्हि एषः ककारः अधुना अच् सम्पन्नः। कुतः? अचि अन्तर्भावः अस्ति अस्य। अच् सम्पन्नश्चेत्
नाम अच् धर्मः तस्य वर्तते, अच् सम्पन्नश्चेत् इको यणचि इत्यस्य प्रवृत्तिः, इत्यस्य प्रवृत्तिश्चेत् सकारोत्तरवर्ति इकारः तस्य स्थाने य इति वर्णः, इकः स्थाने यण् स्यात्। तर्हि का स्थितिः जाता? अनुनास् य क इति, अनुनास् य क अ इति स्थितिः जाता। ततः परं सूत्रमस्ति एकम्, अग्रे पठिष्यते अस्माभिः समासेषु, लोपो व्योर्वलि। तेन किमुच्यते? तत्र वल् परतः वकारस्य अथवा यकारस्य लोपः भवति। नाम वल् प्रत्याहारः यदा परतः भवति, परे भवति, ततः पूर्वं विद्यमानः यः यकारः अथवा वकारः तस्य लोपः भवति। तर्हि अत्रापि यणसन्धिं कृत्वा अस्माकं पुरतः यः वर्णः लब्धः वर्तते सः वर्णः वर्तते य इति वर्णः, एवं खलु? तर्हि तस्य लोपः स्यात्। तर्हि अनुनास् यक् इति खलु आसीत् स्थितिः। लोपव्यर्वलि इत्यनेन यकारस्य लोपे सति अनुनास्क अनुनास्क इति स्यात्। पश्यन्तु व्याख्यायाम्, इति लोपे अनुनास्क इति स्यात् इति अनिष्टः प्रयोगः स्यात्। इकारो न श्रूयेत, अग्रे उच्यते इकारो न श्रूयेत, इकारस्य श्रवणं न स्यात्। अग्रे कथयति श्रूयते च, नाम अनुनासिक इत्यत्र इकारः श्रूयते भोः, परन्तु यदि तत्र प्रत्याहारेषु इतामपि ग्रहणं कृतं तर्हि अस्य श्रवणं तत्र न स्यात्, अपि च अनिष्टः प्रयोगः प्रसृतः स्यात् इत्यर्थः। समीचीनम्। अतः अनुनासिकः इति तत्र ज्ञापकः भवति यत् प्रत्याहारेषु इतसंज्ञकानां वर्णानां ग्रहणं तावत् न भवति इति। अग्रे कथयति अतः प्रत्याहारेषु इतान्न ग्रहणम् इति विज्ञायते इति भावः। अयं विषयः उक्तः एव। यत्तु इत्यतः अग्रे कश्चन विचारः अस्ति। ततः पूर्वम् एकः विषयः यः पूर्वम् उक्तः व्याख्यात्रा तम् अत्रैव स्पष्टीकर्तुम् इच्छामि। तत्र अनुनासिकः इत्यादि निर्देशात् व्याख्यानं पश्यन्तु, उपरि यत् स्थूलाक्षरैः यल्लिखितम्। अनुनासिकः इत्यादि निर्देशात् आदिना, नाम मूले यदुक्तं किम् उक्तम्, अनुनासिकः इत्यादि निर्देशात् इति पङ्क्तौ आदिना त्रिषिमृषिकृषेः काश्यपस्य इत्यादि सङ्ग्रहः, त्रिषिमृषिकृषेः काश्यपस्य इत्यपि तत्र विनिगमकं भवति, नाम ज्ञापकं भवति कस्मिन् सिद्धान्ते यत् प्रत्याहारेषु इतां ग्रहणं न भवति इत्यस्मिन् सिद्धान्ते। पश्यन्तु, अत्रैव पश्यन्तु, त्रिषिमृषिकृषेः काश्यपस्य इत्यस्मिन् सूत्रे अपि त्रिषिमृषिकृषेः इति पदं प्रथमं पदमेव पश्यन्तु। ककारः कुत्र अस्ति इति चेत् कृषेः इत्यत्र ककारः वर्तते। ककारात् परः कः वर्णः वर्तते इति चेत् रि इति वर्णः वर्तते। ततः पूर्वं कः वर्णः वर्तते, अर्थात् ककारात् पूर्वं कः वर्णः वर्तते इति चेत् ऋषि इत्यस्य इकारः वर्तते, षकारोत्तरवर्ती इकारः वर्तते, एवं खलु? तर्हि त्रिषिमृषि कृषेः इत्यत्र मृषि यद्वर्तते तस्य इकारः यः वर्तते तस्मात् इकारात् परः क इति वर्णः अस्ति। समीचीनं। सः क वर्णः अपि यदि अच्त्वं भजेत, अर्थात् अच् प्रत्याहारे यदि मध्यस्थानां वर्णानामपि ग्रहणं कृतं प्रत्याहारसूत्रेषु, तर्हि प्रकृते ककारस्यापि अच्त्वं स्यात्। अच्त्वे सति तत्रापि इको यणचि इत्यस्य प्रवृत्तिः स्यात्। तर्हि त्रिषिमृषिकृषेः इत्यत्र मृषि इत्यस्य यः षि इति वर्तते तत्र षकारोत्तरवर्ती यः इकारः वर्तते तस्य इकारस्य स्थाने यण् स्यात्। का स्थितिः स्यात्? त्रिषि मृष य कृष इति स्यात्। समीचीनं। ततः किं स्यात्? ततः लोपो व्योर्वलि। कुतः? एषः क इति वर्णः तत्र इतसंज्ञकत्वात् अङ्गीकुर्मः, नाम पूर्वपक्षे इतसंज्ञकत्वात् तत्र ऋलृक् इत्यत्र पठितत्वात् प्रत्याहारेषु यदि तस्य प्रवेशः स्यात् तर्हि तस्य अच् संज्ञा अपि अस्ति, अपि च वल् प्रत्याहारे अपि सः अन्तर्भवति। हयवरट् इत्यस्य वकारादारभ्य
हल् इति सूत्रस्य लकारं यावत् वल् इति प्रत्याहारः सिद्धः भवति। तत्र कपै इत्यस्मिन् सूत्रे अपि एषः क इति पठितः वर्तते। अतः त्रिषि मृष तत्र य कृषे अर्थात् अस्य ककारस्य यणत्वं स्यात् तर्हि यणत्वात् तर्हि षि इत्यस्य इकारस्य स्थाने क्षन्तव्यः। अस्य कृषेः इत्यस्य ककारस्य अच्त्वं स्यात् तर्हि अचि परतः मृषि इत्यस्य इकारः यः वर्तते तस्य इकारस्य स्थाने य स्यात् तर्हि त्रिषि मृष य कृषे इति स्यात्। ततः लोपो व्योर्वलि साक्षात् तादृशः एव विचारः यथा अनुनास्कः इत्यत्र कृतः। ततः लोपो व्योर्वलि इत्यनेन षकारस्य यकारस्य लोपः स्यात् तर्हि किमवशिष्येत त्रिषि मृष्कृषेः। तर्हि सूत्रं कथम् उच्येत त्रिषि मृष्कृषेः काश्यपस्य इति। तत्तु सूत्रम् अनिष्टम् अथवा अत्र एषः प्रयोगः एव अनिष्टः, इदं विधानम् एव अनिष्टं यत् प्रत्याहारेषु इतां ग्रहणं भवति इति। अतः प्रत्याहारेषु इतां ग्रहणं न भवति इति कृत्वा तत्र त्रिषिमृषिकृषेः काश्यपस्य इत्यत्रापि तत्र यण्कार्यं न दृश्यते, अपि च इकारस्य स्थाने तत्र य न भवति, अपि तु सः इकारः तथैव तद्वद्देव तिष्ठति इत्यर्थः इति द्वितीयस्य ज्ञापनस्य स्वारस्यं वर्तते। इदं द्वितीयं ज्ञापनं यद् वर्तते तत्तु यद्यपि मूले नोक्तं परन्तु व्याख्यात्रा स्वयं तत्र विचारः कृतः इति कृत्वा अत्र तत् प्रतिपादितं। समीचीनम्। एवञ्च तत्र एतावता अस्माभिः प्रत्याहारेषु इतां ग्रहणं कुतः न भवति इत्यस्मिन् विषये कश्चन अंशः अत्र पठितः। भवन्तः मन्ये एतम् अंशं विचार्य अग्रे पठन्ति। वयम् इतः अग्रे अग्रिमान् विषयान् अपि आदौ तु एतत् सम्बद्धः एव कश्चन विषयः चर्चयिष्यते। ततः परं सन्ति विशिष्टाः विचाराः अन्येपि अग्रे आगमिष्यन्ति। अचिरेण ऊकालोध्रस्व इत्यादिसूत्रस्यापि आरम्भः भविष्यति। अद्यतनपाठाय तु अद्य अत्रैव अस्माभिः विरामः दीयमानः वर्तते। अतः मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च संज्ञाप्रकरणस्य दशमः एषः पाठः अपि तत्र सम्पन्नतां याति। अग्रिमे 11 पाठे वयं पुनः उपस्थिताः भविष्यामः। तावत्पर्यन्तं सर्वेभ्यः श्रोतृभ्यः नमः। मङ्गलाचरणं कृतम् इति मन्ये। अस्तु।